සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස ඉතිවිසෝ භගවාරහං සම්මා සම්බුද්ධෝ විද්‍යාචරණ සම්පන්නෝ සුගතෝ ලෝකවිදු අනුත්තරෝ පුරිස ධම්මසාරතේ සත්තා දේව මනුස්සානං බුද්ධෝ භගවාති ස්වාක්ඛාතෝ භගවතා ධම්මෝ සම්දිට්ඨිකෝ අකාලිකෝ ඒහිපස්සිකෝ පනයිකෝ පච්චත්තං වේදිතබ්බෝ විඤ්ඤුහීති සුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ උජුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ ඥායපටිපන්නෝ භගවතෝ ශාවක සංඝෝ සාමීචපටිපන්නෝ භගවතෝ ශාවක සංඝෝ යදිදං චත්තාරි පුරිසයෝගානි අට්ඨ පුරිස මොග්ගලායේ භගවතෝ ශාවක සංඝෝ ආහුනේයෝ පාහුනේයෝ දක්ඛිනේයෝ අංජලි කරණීයෝ අනුත්තරම් පුඤ්ඤක්කෙත්තං ලෝකස්වාති තේන සච්ච වජ්ජේන පාතු තං රතනත්තයං ඒතේන සච්ච වජ්ජේන පාතු තං රතනත්තයං ඒතේන සච්ච වජ්ජේන පාතු තං රතනත්තයං එවං මේතු තං ඒකං සමයං භගවා සාවත්තියං විහෙරති ජේතවනේ අනාථ පිණ්ඩිකස්ස ආරාමේ අතකෝ අඤ්ඤතරා දේවතා අභික්ඛන්තාය රත්ත්‍ය අභික්ඛන්තවන්නා දේවල කප්පං ජේතවනං ඕවාදිත්වා යේන භගවා තේන පදං කමි උපදං කමිත්වා භගවන්තං අභිවාදෙත්වා ඒකමන්තං අට්ඨාදී ඒකමන්තං තථා කෝතා දේවතා භගවන්තං ගාතාය අජ්ජවාදී බහු දේවා මනුස්සාච मंगलालय चिंतयुं आकांगमाना स्वत्तानं ब्रूहि मंगलमुत्तमं असेवनाच बालानं पंडितानं च देवना पूजा च पूजनीयानं एतं मंगलमुत्तमं पतिरूपदेशवादो च उपे च कथपुण्यता ततम्मा पणिति च एतं मंगलमुत्तमं बाहुतश्चां च दिक्पञ्च विनयो च सुदीक्षितो सुभाविता च वाचा एतं मंगलमुत्तमं माता पितु पट्टाणं पुत्रदारत्वंगो अनाकुला च कम्मन्ता एतं मंगलमुत्तमं दानं च धम्मचर्या च ज्ञातकानं च पण्डवो अनवज्यानि कम्मानि एतं मंगलमुत्तमं आरति विरति बाबा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मंगलमुत्तमं आरति विरति बाबा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मंगलमुत्तमं गारभोज निवातो च संतुष्टि च कथञ्जुका कालेन धम्मतवनं एतं मंगलमुत्तमं कन्तेजसो वचत्वता समनानं च दर्शनं कालेन धम्मसागच्छा एतं मंगलमुत्तमं तपो च ब्रह्मचर्यं च अतिरक्षान् दर्शनं निब्बाणदक्षगिर्या च एतं मंगलमुत्तमं पुट्टात्तलोकधम्मे चित्तं यात्तन काम्पते अतोकं विरजं एतं मंगलमुत्तमं एतादिदानि गत्वान सब्बत्तमपराजिता सब्बत्तवुत्तिं गच्छन्ति तन्ते सम्मङ्गलमुत्तमन्ति एतेन सत्यवज्येन स्वस्तिते होतु सर्वदा एतेन सत्यवज्येन सर्वरोगो विनश्यतु एतेन सत्यवज्येन होतु ते जयमङ्गलं ज्ञानिदभूतानि समागतानि पुम्मानि माया निवान्तरे के तब्बे भूता सुमना भवन्तु अतो विरक्काच्च गुणान्तु बाधितं तस्माय भूता निधामे तदब्बे मित्तं करोतमानुदयापयाय दिवाचरतो जरन्ति बलिं तस्माय निरक्कतात्ममत्ता यं किञ्चित्तं इदवाहुरण्वा तग्गे द्वायं रत्नं पनीतं ननु समं अत्ति तथागतेन इदं विबुद्धे रत्नं पनीतं एतेन सख्येन दुवत्योतो कयं विरागम् अमतं पणितं यदज्ञादाख्य मुनि समाहितोन तेन धम्मेन समत्तिकिञ्चि धम्मे रत्नं पणितं एतेन दच्चेन दुवत्योतो यं बुद्धदिक्तो परिवर्णयितु चिन्समाधिमानन्तरिकन्यमाहो समाधिनाथे समो न विद्यते इदं धम्मे रत्नं पणितं एतेन दच्चेन दुवत्योतो ये पुगल नाट्यतम्पदत्ता चत्तारे तान्युगानि वन्देते दक्षिणेयादु ततसावकायेते रुचिन्नानि महाफलानि इदं संगे रत्नं पणितं एतेन दच्चेन दुवत्योतो ये दुःखयुक्ता मनदादलेन निखामिनो तमसासनं वीते पत्तिवत्तानि कम्बिगये श्रद्धामुदानि स्तुतिं पुण्यमाना इदं संगे रत्नं पणितं एतेन दच्चेन दुवत्योतो यतिन्दकीलो पटवेदोद्या चतुभ्य देव्य संपकम्प्यो ततुर्मं सपुरुषं वदामि योर्यदक्षाणि अविच्यपतति दव्यसङ्गे रत्नं पणितं एतेन दच्चेन दुवत्योतो ये अर्यदक्षाणि भावयन्ति
ධම්මීර මඤ්ඤේන උදේතානේ කිංජාපිතේ වන්ති පුතප්පමත්තාන දේවවමට්ඨමං ආදියන්තේ ධම්මග්ගේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ දුරාවත්ත දක්ඛන සම්පදාය තයසු ධම්මා ජයතා භවන්ති සක්කාය දිට්ඨි විචිකිච්ඡතං ච සීලබ්බතං වාපිය දත්තකින්ජේ චතුවවායේ ච විප්‍රමුද්ධෝ ච චාර්ථානානිය බබ්බෝ කාතුං ධම්මග්ගේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ දෝකින්ජාප්තෝ කම්මං කරෝති පාපමං කායේන වාචා උදජේතදාවා බබ්බෝ දෝතං පටිච්චාදාය බබ්බතා දික්ඛ පදතුත්තාය ධම්මග්ගේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ තෝණප්ප කුම්භේ යතා බුදු සග්ගේ ගිම්මානමාදේ පඨමන්තෙන් මේ තතෝ මන් ධම්මෝරං අදේසයි නිබ්බාන ගාමි පරමංගතාය ධම්ම බුද්දේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ තෝරෝ වරඤ්ඤු වරදෝ වරාරෝණුතරෝ ධම්මෝරං අදේසයි ධම්මි බුද්දේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ තෝ කීනම් පුරාණං නවන්නත්ති නම්බවං විරාතයත්තාගේ බවමින් තේ කීන මේ ජාවිරොල් චන්දානින් පන්දිරාය කායම් පදීපෝ ධම්මංගේ රතනම් පරිතං ඒතේන දච්චේන දුවත්යෝ දෝයානි දවතානි සමාගතානි මුම්මානි වායානි වංකරිකේ තථාගතං දේව මනස වෝය සම්බුද්ධං නමස්සාම් තුවත්යෝ දෝයානි දවතානි සමාගතානි මුම්මානි වායානි වංකරිකේ තථාගතං දේව මනස වෝය ධම්මං නමස්සාම් තුවත්යෝ යානි දවතානි සමාගතානි මුම්මානි වායානි වංකරිකේ තථාගතං දේව මනස වෝය සංගන් නමස්සාම් තුවත්යෝ තෝයේ තේන සච්චවජ්ජේන දුක්ඛා උපසමෙන්තු තේ සච්චවජ්ජේන भयावोपदमेन्तुते तेन सच्चवज्जेन रोगावोपदमेन्तुते कारणीयमन्तकुतलेन यन्तं संबद्धं अभिधमेन च दको योजसु योजसो योजसमुद्वनसमानि सन्तोषो यदुरोच अपगेचोज बल्लोकबुद्धि सन्तिश्रेवचन करोच अपगब्बोकुलेत्वनुगिद्धो न च बुद्धं समाचरे किञ्जेन विज्ञोपरे भवदेयन्तु विनो वा केविनोऽन्तु सभ्ये दत्ता भवन्तु सुखितत्ता एकीचि पाणभूता ते तथा वा तावरावाणो ते साधिका वा ये महान्ता वा मध्यमारातकानुकतूला दिक्खा वा ये वाद्दिक्खा ये च दूरे वसन्त्य विदूरे भूता वा सम्भवेति वा सभ्ये दत्ता भवन्तु सुखितत्ता न परो परन्निकुप्येत नातिमन्येत कत्तचिनङ्गं चे व्यारोधना पटिगतज्ञान अन्यमन्यत दुःखमिच्छेय मातायताण्यं पुत्रं आविभाय पुत्रमनुरक्के वंशसर्वभूतेषु मानसंभावे अप्रिमाणं मेत्तं च सर्वलोकस्मिन् मानसंभावे अप्रिमाणं बुद्धं अदोषतिर्यं च असंवादं वीरं अथपत्तं दिक्तं चरं नितिन्नो वा सयानो वा यावतास्तु विगतमिद्धो एतं सतिं अधिष्ठेय ब्रह्मवेदं विहारं विदबाहु दिक्तिं च अनुपगम्मतीलवा दर्शनेन सम्पन्नो कामे दुविनेयेदं नैजातु गब्बदीयं पुनरेतीति एतेन सच्चवज्येन सोत्थिते होतु सर्वदा एतेन सच्चवज्येन सपरो विनश्यतु एतेन सच्चवज्येन होतु ते मङ्गलं तन्नं करो महावीरो वेदं करो महायतो धरणं करो लोकहितो दीपं करो युतिन्दरो कुण्डञ्यो जनपामुखो मङ्गलो पुरिरातवो सुमनो धीरो रेवतो रतिवर्धनो शोभितो गुणसम्पन्नो अनुमदस्ते जनुत्तमो पद्मो लोकभज्योतो नारदो वत्परसारथि पदुत्तरो दत्तदारो सुमेधो अग्गपुग्गलो दुजातो सब्बलोकग्गो पेदस्ति नराधभो वत्तदस्ति कारुणिको धम्मदस्ति तमोनुदो सिद्धत्तो अस्मो लोके तिष्ठो वरदसङ्गुरो बुद्धो वरदसम्बुद्धो विपत्ते ज्ञानोपमोदके सर्वैतो दत्तावेत्तभूतगदायको ककुनन्दो दत्तवाहो गुणागमनो रणञ्जो कस्तको विसम्पन्नो गौतमो सत्यपुग्गवो तेन सच्चेन शीलेन अन्तिमित्तबलेन च ते पितङ्गनुरक्षन्तु आरोग्येन सुखेन च तेन सच्चेन शीलेन अन्तिमित्तबलेन च ते पितङ्गनुरक्षन्तु आरोग्येन सुखेन च तेन सच्चेन शीलेन अन्तिमित्तबलेन च ते पितङ्गनुरक्षन्तु आरोग्येन सुखेन च महाकारुणिको नाथो हिताय सब्भवान् नम्भूरे त्वापारमे सब्भावत्तो सम्बोधिमुत्तमं एतेन सच्चवज्येन होतु ते जय मङ्गलं जयन्तो बोधियामूले सख्यानं नन्दिवर्धनो एवं तुयं जयोतु जयतु जय मङ्गलं सत्कत्वा बुद्धरत्नं ओषधं उत्तमं रङ्गितं देवमनुष्ठानं बुद्धदेयेन दोत्तिना नत्तन्तु बद्धवा लभ्ये दुःखावपदे सत्कत्वा धर्मरत्नं ओषधं उत्तमं वरं परिलाहोपनमनं धर्मदेयेन दोत्तिना
నతంతు బద్ధవాసభ్యే భయావోపలమిందుతే సక్కత్వా సంకరతనం మోదనం ఉత్తమం రంగావునీయం పావునీయం సంగతే ఏన దొత్తినాన తంతు బద్ధవాసభ్యే రోగా ఉపలమిందుతే అంకించరతనం లోకే విద్యతే విదాపుదూరతరం బుద్ధతమం నత్తే తస్మాదుద్ధిబాంధుతే అంకించరతనం లోకే విద్యతే విదాపుదూరతరం ధర్మతమన్నత్తే తస్మాదుద్ధిబాంధుతే అంకించరతనం లోకే విద్యతే విదాపుదూరతనం సంగతమన్నత్తే తస్మాదుద్ధిబాంధుతే నత్తి వేదరణం అన్యం బుద్ధో వేదరణం వరంగేతే సత్యవజ్జేన होतु ते जय मंगलं नाति मे शरणं मन्यं धम्मो मे शरणं वरमे तेन सत्यवज्जेन होतु ते जय मंगलं नाति मे शरणं मन्यं धम्मो मे शरणं वरमे तेन सत्यवज्जेन होतु ते जय मंगलं सभ्येभ्यो व्यज्यन्तु सबरोगो विनश्यतु माते भवत्मन्तरायो सुखी दीर्घायुको भव भवतु सद्मङ्गलं रक्षन् सर्वदेवता सर्वबुद्धानुभावेन सदा सत्यवासुते भवतु सद्मङ्गलं रक्षन् सर्वदेवता सर्वधर्मानुभावेन सदा सत्यवासुते भवतु सद्मङ्गलं रक्षन् सर्वदेवता सर्वसङ्गानुभावेन सदा सत्यवासुते नक्कतयकभूतानां पापगानि मारणा परित्तसानुभावेन हन्तुते संगुपद्धवेन कतयकभूतानां पापगानि मारणा परित्तसानुभावेन हन्तुते संगुपद्धवेन कतयकभूतानां पापगानि मारणा परित्तसानुभावेन हन्तुते संगुपद्धवे यन्तुर्निमित्तं मंगलञ्चैव चामनापोतपुनस्तदो पापगो दुःखविरङ्गकण्ठं बुद्धानुभावेन विनाशमिन्द्रो यन्तुर्निमित्तं मंगलञ्च यो चामनापोतपुनस्तदो पापगो दुःखविरङ्गकण्ठं धम्मानुभावेन विनाशमिन्द्रो यन्तुर्निमित्तं मंगलञ्च यो चामनापोतपुनस्तदो पापगो दुःखविरङ्गकण्ठं संगानुभावेन विनाशमिन्द्रो दुःखपत्ताय निर्दुःखा भयपत्ताय निर्भया शोकपत्ताय निशोका कुन्तु सभ्ये विभान्नो सभ्ये चक्रवालेषु यक्का देवाय ब्रह्मणो यं अम्मे कथं पुण्यं सप्तसम्पत्तिदायकं लभ्ये तं अनुमोदित्वा नमग्गासासनेन तापमादरयिता उन्तु आरकादविदेरतो साधुनस्य लोकस्य उद्धि भवतु सब्बजा शासनं च लोकं च देवारक्षन्तु सब्बजा सद्धिन्वन्तु सुखे सभ्ये परिवारे यत्तनोऽनिगासुमना उन्तु साधव्ये ज्ञाति विराजतो वा चोरतो वा मनुष्यतो वा अग्नितो वा उदकतो वा विकाजतो वा काणवतो वा कण्टकतो वा नखतो वा जनपदरोगतो वा सद्धम्मतो वा असंदिग्धितो वा सत्पुरुषतो वा चण्डात्यात्मिको नो पुराय विचिकमणि सप्पदीपे अच्युतराज्यतो करमयदयकरपदादि नानाभयतो वा नानारोगतो वा नाना उपद्रवतो वा आरक्षन् गण्णन्तु विद्यावता जम्मे सम्पदं पुण्यसम्पदं लभे देवानुमोदन्तु सप्तसम्पत्ति विद्यादानं ददन् श्रद्धाय शीलं रक्षन् सप्तदा पावनाभ्यता उन्तो गच्छन्तु देवतागता सभ्ये बुद्धाबलपत्ता वच्चे गाणन्यं पदन्नरान्तानञ्जरेयेन रक्षं बन्धानि लभतो सभ्ये बुद्धाबलपत्ता वच्चे गाणन्यं पदन्नरान्तानञ्जरेयेन रक्षं बन्धानि लभतो सभ्ये बुद्धाबलपत्ता वच्चे गाणन्यं पदन्नरान्तानञ्जरेयेन रक्षं बन्धानि लभतो अकालट्टायुम्मट्टा देवानागामैन्दिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकदासनं आकाशट्टायुम्मट्टा देवानागामैन्दिका पुण्यन्तं